फलस्रुदीम् इदं कीर्तनीयस्य यस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्याणाम् अशेषेण प्रकीर्तितं यदिदं शृणुयां नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रेकसमानवः वेदान्धो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्योदनसंवृत्तः स्यात् शूदृ सुगममाप्नुयात् धर्मार्थी प्राप्नुयाद्धर्मम् आर्ताति सार्तमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्तिसाप्नुयात् प्रजा भक्तिमान्यस्वदोताय सुषिस्तत्कधमानसः सहस्रं वासुदेवस्य नाम्नामेतत्प्रकीर्तयेन् यशः प्राप्नोति विपुलम् ज्ञानीप्राधान्यमेव च असलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वसिदाप्नोति वीर्यं तेजस्व विन्दति भवत्य रोगो तुधिमान् बलरूपगुणान्विदः रोहार्थो मुच्छेदो रोगात् भक्तो मुच्छेदबन्धनात् भयान्मुच्छेदबीजस्तु मुच्छेदावन्न आपदः दुर्गाण्य पुरुष पुरुषोत्तमं सुवन्नाम सहस्रेण नित्यं वासुदेव वासुदेवश्रयो मात्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याधिब्रह्मसनातनं न वासुदेवभक्तानां अशुभं विद्यरे क्वसेत् जन्मृत्युजराव्याधिभयं नैवो भजायदे इमं स्व श्रद्धा न श्रद्धा भक्तिसमन्विदः युजेदात्मा सुभशान्ति श्रीश्रुधिसमृदि कीर्तिभिः न क्रोधो न समाचर्यं न ना लोभो नाशुभामधिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे त्यस्य चन्द्रार्कनक्षत्रं कंतिसोपूर्महोदधि वासुदेवस्य वीर्येण विद्रुदानि महात्मनः ससुरासुरगन्धर्वं सयषो जवत्पसे वर्ततेदं कृष्णस्य ससरासरम् इन्द्रियाणि मनोबुद्धिस्सत्त्वं तेजोबलं धृदी वासुदेवोत्महा न्याहुः क्षेत्रं क्षेत्रण्य एव च सर्वाहमाना आसार प्रथमं परिकल्प्यते आसार प्रथमो धर्मो धर्मस्य प्रभुरच्युदः ऋषेपितरो देवा महाभूतानि दादवा जङ्गमा जङ्गमं सेदं जगन्नारायणोद्भवं योगज्ञानं ददासाङ्ग्यं विद्याशिल्पादिकर्मचः वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनान् एको विष्णुर्महद्भूतं बृहत् भूधान्यनेकसः त्रीन्लोकान् व्याप्य भूदात्मा बुक्ते विश्वव्ययः इमं सवं भगवतो विष्णोर्व्यासेन कीर्तितं भडेति इच्छेत्पुरुष श्रेयः प्राप्तुं सुगन सुगानिशः विश्वेश्वरमजं देवं जगत्प्रभुमव्ययं भयन्दिये पुष्कराशं नदेयांदी यान्दीप्रभाववं नदे यान्दीप्रभाववं ॐ नम इति अर्जुनौ वाचा बद्मभद्रविशालाश पद्मनाभसुरोत्तमः भक्तानामनुरक्तानां त्रादा भवजनार्तनक यो ॐ नाम सहस्रेण சோதுமிட்சதி பாண்ட சோகமேகேனோகேனேசயம்சய ஓம் நம இரே வியசோ வாச வாசனுதேவீ தே ஜகத் துவூதீ வாசுதேவோதேவோஸ் சுத ஓம் நம இவாச்ச केनोपायेन लघुना विष्णो नाम सहस्रगं पठ्यते नित्यं श्रोतुमिच्छां व्यगं प्रभो ईश्वर उवाच श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति ரே ராமே மனோரமே சகசிரநூலியம் ராமநரே ஸ்ரீராம நாம வரன ஓம் நம இட்ம நமோஸ்வந்தய சகசிரமூர்த்தே சகசிரபாதீசிருபாவே சகசிரநாஷா சாஸ்வகோட்டியே நம श्रीसहस्रकोटीयुगदारिण ॐ नमहि संजयो वाचा यत्र योगेश्वर कृष्णो यत्र भार्थ धनुर्धरः तत्र श्रीविजयो भूधे धृवानिधीर्मीर्ममः वाचा अनन्या सिद्धयन्तो वां निजगजनापर्युपासदे तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय सदुष्कृतान् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषन्नासिलासभीता कोरेषु स व्याधिषु वर्धमाना सङ्गीत्यनारायणशब्दमात्रं विमित्तदुःखासु विनो भवन्तु ആർത്ത വിഷന് ശിഥി സബിദോരേഷ സ വ്യാധിഷു വർദ്ധമാന സീതൃത്യനാരായണ ശബ്ദമാത്രം വിമുക്തുഃഖാസ്ുവിനോഭവ